श्री मद्वाल्मीकि रामायणं सुन्दरकाण्डं द्वादश शः सर्गः प्रत्यक्ष दृष्टमपि हनुमन्तं स्वप्नम विभाव्य स्वप्ने कपिदर्शनं अनरतावहमिति मनवान सीता रामादि कुशलं परिचिन्त्यात कारणान्तरा इस्थस्य स्वप्न स्वप्निकत्वं निश्चिन्वाना हनुमदयुक्तस्य यातात्यसिद्धये सिद्धये प्रार्थयते ततः शाकान्तरे लीनं दृष्ट्वा वेष्टितार्जुनसवस्त्रं तं विद्युत्सङ्गातपिङ्गलं साददर्शकपिं तत्र प्रश्रितं प्रियवादिनं पुल्लाशोको

सा दृष्ट्वा हरिश्रेष्ठं विनीतवदमवस्थितं मैथिली चिन्तयामास विस्मयं परमं गता अहो भीमामिदं सत्वं, वानरस्य दुरासदं दुर्निरीक्ष्यमिदं मत्वा पुनरेव मुमोहसा विललापभृशं सीता करुणं वयमोहिता राम रामेति दुःखार्ता लक्ष्मणेति च भामिनी

विनीतवदुपागतं मैथिली चिन्तयामास स्वप्नोऽप्यमिति भामिनी सा वीक्षमाना पृथुभग्नवक्त्रं शाकामृगेन्द्रस्य यतोक्तकारं ददश पिङ्गप्रवरं महार्हं वातात्मजं बुद्धिमतां वरिष्ठम् सा मां समीक्ष्यैव वृषं विपन्ना गीता सुकल्पेव बभूव सीता चिरेण संज्ञां प्रतिलभ्य चैव विचिन्तयामास विशालनेत्रा स्वप्नो सभा सयायं निकृतोऽद्य दृष्टः शाकामृग शास्त्रगणैर्निषिद्धः स्वस्यस्तु रामाय स लक्ष्मणाय तथा पितुर्मे जनकस्य राज्ञः स्वप्नोहिनायम् नहि मेस्ति निद्रा शोकेन दुक्केन च पीडिताया सुखं हि मे नास्ति अयो यतो विहीन मतेनेन्द्रु तेनेन्दु पूर्ण प्रतिमाननेन रामेति रामेति सदैव बुद्ध्या विचিন্ত्या वाचा ब्रुवती तमेव तस्यानुरूपं च कथां तदर्थाम् एवं प्रपश्यामि तथा शृणोमि अहं हि तस्याद्य मनोभवेन सम्पीडिता तद्गत सर्वभावा विचिन्तयन्ती सततं तमेव तथैव पश्यामि तथा श्रुणोमि मनोरथ चिन्तयामि तथापि बुद्ध्यापि वितर्कयामि किं कारणं तस्य हि नास्ति रूपं सव्यक्तरूपश्च वदत् ययम्म नमः वाचस्पतिये सवज सवजृने स्वयं भूवे चैव हुताशनाय तनेन उक्तं यदि धम्म ममागम ममाग्रतो वनौकसा तच्च तथास्तु नान्यता इत्यादि श्री मद रामायने वाल्मीकिये आदिकાવ्ये सुंदरकाण्डे द्वादश सर्गः